संसार कूपे पतितो त्यगाधे मोहांधपूर्णे विषयाधितप्ते करावलंबं मम देहि देव करावलंबं मम देहि देव गोविंद दमो धर्माधवेति गोविंद दमो धर्माधवेति गोविंद दमो संसारः कूपसदृशः अस्मिन् अगाधसंसारकूपे सर्वे पतिताः सन्ति। सर्वे अतिशयं दुःखम् अनुभवन्ति। संसारकूपे पतितोत्यगाधे कीदृशः संसारकूपः? संसारकूपे पतितोत्यगाधे मोहांधपूर्णे विषयाधितप्ते विषयपरिपूर्णः मोहेन अंधकारमयः। अत्र मोहः अस्ति। मोहः अर्थात् किं कर्तव्य विमूढता मनुष्यान् पीडयन्ति दूयन्ति। विषयाः एव मनुष्यान् भ्रमितान् कुर्वन्ति। महान्धपूर्णे विषयाधितप्ता सर्वे विषयेण अधितप्ताः सन्ति। संसारकूपे पतन्तः जनाः विषयम् अनुभवन्ति। विषयस्य प्रभावेण आनन्दम् अनुभवन्ति। आनन्दात् अधिकं म्रियमाणाः भवन्ति। दुःखैः प्रपीडिताः सन्तः। संसारकूपे पतितोत्यगाधे मोहांधपूर्णे विषयाधितप्ते सर्वे विषयैः एव पीडिताः सन्ति। हे प्रभो करावलंबं मम देहि देव हे देव हे गोविंद हे माधव यथा कूपपतितस्य जनस्य रक्षा रज्ज्वा क्रियते तथैव हे परमात्मा भवन्तः सहायता रूपी रज्ज्वा स्वाशीर्वादरूपी रज्ज्वा एव अस्मान् संसारकूपात् निष्कासयन्तु इति त्रायन्ति इति रक्षां कुर्वन्तु इति अत्र प्रार्थना क्रियते। परमात्मानं विना न कोऽपि त्रातुमर्हति संसारकूपात्। येन संसारः रचितः येन लीला दृष्टा स एव संसारात् अस्मान् त्रातुम् अर्हति। न तं विना अन्यः कोऽपि। नमो नमः नमो नमः।